श्रीगुरुभ्यो नमः। प्रार्थाय प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव हिमकुर्वता सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूढं दुर्योधनस्तदा आचार्य उपसंगम्य राजा वचनमब्रवीत्। पश्चैतां पाण्डुपुत्राण आचार्य महतीं चमूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुना समायुधिः व्यूढानो विराटश्च द्रुपदश्च महारथः। दुष्टकेतुष्टकीतानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैद्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वविधा महारथाः। अस्माकं तु विशिष्टाये तामि भोजाद्विजोत्तमा नायका मम सैन्यस्य सन्नार्थं तां प्रवीण्विते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमगति सतैव च अन्ये च बहवः शूरा मदत्ते केट्टजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। ಧನ್ಯವಾದಗಳು.